श्री गुरुभ्यो नमः हरिः ॐ श्री कृष्ण परब्रह्मणे नमः। ॐ श्री कृष्ण परब्रह्मणे नमः। श्रीमद् भगवद् गीता श्रीमद् भगवद् गीता अथ द्वितीयोऽध्यायः। अथ द्वितीयोऽध्यायः सांख्ययोगः। सांख्ययोगः श्रीभगवानुवाच। श्रीभगवानुवाच आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् पश्यति कश्चिदेनम्। आश्चर्यवत् वदति तथैव चान्यः। आश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैन मन्यश्रुणोति। आश्चर्यवच्चैन मन्यश्रुणोति। श्रुत्वाप्येनं वेद न चैव कश्चित्। श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यश्रुणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवच्चैनमन्यश्रुणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यश्रुणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवद्वदति तथैव चान्यः। आश्चर्यवच्चैनमन्यश्रुणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यमवध्योऽयम्। देहि नित्यमवध्योऽयम्। देहे सर्वस्य भारत। देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि। तस्मात् सर्वाणि भूतानि। न त्वं शोचितुमर्हसि। न त्वं शोचितुमर्हसि। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। देहि नित्यमवध्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य। स्वधर्ममपि चावेक्ष्य। न विकम्पितुमर्हसि। न विकम्पितुमर्हसि। धर्म्याद्धियुद्धाच्छ्रेयोऽन्यत्।
धैर्याधियुद्धा चेयोन्यत क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्म्याधियुद्धा चेयोन्यत क्षत्रियस्य न विद्यते धर्म्याधियुद्धा चेयोन्यत क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्म्याधियुद्धा चेयोन्यत क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि धर्म्याधियुद्धा चेयोन्यत क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् लभन्ते युद्धमीदृशम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत्त्वमिमं धर्म्यम् संग्रामं न करिष्यसि संग्रामं न करिष्यसि ततस्वधर्मं कीर्तिञ्च ततस्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततस्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि ततस्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततस्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि ततस्वधर्मं कीर्तिञ्च हित्वा पापमवाप्स्यसि हरिः ॐ तत् हरिः ॐ तत्सत्